कीलकं 4, 5, 6 श्लोकास्। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्का मिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्नोति सुपुण्येन तां यथावन्नियन्त्रणाम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्नोति सुपुण्येन तां यथावन्नियन्त्रणाम्। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा नियन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्नोति सुपुण्येन तां यथावन्नियन्त्रणाम्। कीलकं 7, 8 and 9। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः। कृष्णायां वा चतुर्दश्यामष्टम्याम् ಅಂದರೆ ಅಷ್ಟಮ್ಯಾಮ್ ಅಂತ ಓದಬೇಕು वा समाहितः। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यत्यैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं। ददाति प्रतिगृह्णाति नान्यत्यैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं। यो निष्कीलां विधायैनां नित्यं जपति सुस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। यो निष्कीलां विधायैनां नित्यं जपति सुस्फुटं स सिद्धः स गणः सोऽपि स गन्धर्वो जायते नरः। सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं। यो निष्कीलां विधायैनां नित्यं जपति सुस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः।